मरणात् द्वादशे तान् नामानि पठन्ति शृण्वन्त्यपि विद्यारम्भे विवाहे ते प्रवेशे निर्गमे तथा सङ्ग्रामे सङ्कटे चैव विघ्नस्तस्य न जायते। शुक्लाम्बरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्ते। विघ्नेश्वराय वरदाय सुरप्रियाय लम्बोदराय सकलाय जगद्विताय नागाननाय श्रुतियज्ञे विभूषिताय गौरीसुताय गणनाथ नमो नमस्ते। ओम श्री महागणपति देवताभ्यो नमो नमः। सर्वेभ्यो देवभ्यो नमः। हळदी कुंकू देवाच्या पायाला लावायचे। ओम श्री महाइष्टदेवताभ्यो नमः, कुलदेवताभ्यो नमः, ग्रामदेवताभ्यो नमः, स्थानदेवताभ्यो नमः, वरुणदेवताभ्यो नमः, सर्वेभ्यो देवभ्यो नमः, सर्वेभ्यो ब्राह्मणभ्यो नमः। ओम श्री महागणपति देवताभ्यो नमो नमः। शिवगौराः प्राणप्रतिष्ठा पूजन प्रीत्यर्थः श्री महागणपति देवता पूजन करिष्ये। ओम लाभस्तेषा जयस्तेषा कुतस्तेषा पराजयः येषाम् इन्दिवरश्यामो हृदयस्थो जनार्दनः। विनायकं गुरुबाणु ब्रह्मा विष्णु महेश्वरान् सरस्वतीं प्रणम्यादौ सर्वकार्यार्थसिद्धे अपेक्षितार्थसिद्ध्यर्थ पूजतो सुरासुरे सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। सर्वेश्वरब्धकार्येषु त्रयस्त्रिभुवनेश्वरा देवादिश्यन्तु न सिद्धिं ब्रह्मेशान जनार्दनः। गंगे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेस्मिन् सन्निधि कुरु। ओम श्री महागणपति देवताभ्यो नमो नमः। शिवगौरा पूजन प्रीत्यर्थः श्री महागणपति देवता पूजन करिष्ये। ओम श्री महागणपति देवताभ्यो नमो नमः। सर्वेभ्यो देवेभ्यो नमः, सर्वेभ्यो ब्राह्मणभ्यो नमो नमः। कलशस्य मुखे विष्णु कंठे रुद्र समास्थितः मूलतत्र मध्ये मातृगणसुतः वृक्षतु सागरा सर्वे सप्तम दीपं वसुंधराः ऋग्वेद यजुर्वेद सामवेद अथर्वः अंगस्य सहिता सर्वे शांती पुष्टी गरीतताः। कलशावर ठेवायचं। ओम श्री महाकलश देवताभ्यो नमो नमः। ओम श्री महाकलश देवताभ्यो नमो नमः। सर्वेभ्यो देवभ्यो नमः, सर्वेभ्यो ब्राह्मणभ्यो नमो नमः। ओम श्री महागणपति देवताभ्यो नमो नमः। शुभं करोतु कल्याणम् आरोग्यं धन संपदा शत्रुवृत्ति विनाशाय दीपज्योतिर्नमस्तुते। दीपज्योति परब्रह्म दीपज्योतिर्जनार्दन दीप हरतु मे पापं दीपज्योतिर्नमस्तुते। शिवगौरा पूजन प्रीत्यर्थ श्री महादीपदेवताभ्यो नमो नमः। समयच्या खाली ठेवायचे, समयच्या खाली हळदी कुंकूचा टीका लावायचा। गंधधारा दुरादर्शा नित्यपुष्टांकरिषिणी ईश्वरी सर्वभूतानां तामी होपवै श्रियं मनसकामाकोति वाचे सत्यमशमयी पशूनां रूपमन्यस्य मयी श्रीयतां यशः। या प्रत्येक सुपारीला हळदी कुंकूचा टीका लावायचा आणि या श्रीफळ लावायचा। ओम सहस्र शीर्ष पुरुष सहस्राक्ष सहस्रपाद सहभूमिश्वतो वृत्वा अत्यतिष्ठदशाङ्गुलं पुरुषम् एवेदं सर्वं यद्भुतं यच्च भव्यम् उत्तमावृत्तशेषान् यद्यनानो तरुणति एतावानस्य महिमा अतजायाङ्गापूरस्य पादस्य विश्वभूतान् सजात्यच्च पश्चात् पश्चाद्भूमि मतो पुरा तर्यद्यन् बर्हि प्रोक्षणं च जातपगतः। ओम श्री महागणपतिर्देवताभ्यो नमो नमः। शिव पार्वती प्राणप्रतिष्ठा पूजन प्रीत्यर्थः श्री महागणपति देवता पूजन करिष्ये। पायाजवळ ठेवायचं। सर्वेभ्यो देवभ्यो नमः, सर्वेभ्यो ब्राह्मणभ्यो नमो नमः। ओम श्री महागणपति देवताभ्यो नमो नमः। शिवगौरा प्राणप्रतिष्ठा पूजन प्रीत्यर्थ श्री महाकुलदेवता पूजन करिष्ये। ओम श्री महागणपतिर्देवताभ्यो नमो नमः। सर्वेभ्यो देवभ्यो नमः, सर्वेभ्यो ब्राह्मणभ्यो नमो नमः। ओम श्री महास्थानदेवताभ्यो नमो नमः, वरुणदेवताभ्यो नमः, ग्रामदेवताभ्यो नमो नमः। ओम श्री महागणपतिर्देवस्य अद्य वैवस्वतमन्वन्तरे कलियुगे प्रथमचरणे भरतवर्षे भरतखंडे जम्बूद्वीपे दंडकारण्यदेशे गोदावर्या दक्षिण तीरे शालिवान शके 1943 प्लवनाम संवत्सरे दक्षिणायने वर्षा ऋतुः भाद्रपद मासे शुक्लपक्षे सप्तमी स्थितिः शुभवारे सोमवारे शुभः नक्षत्राः ज्येष्ठः शुभः राशिस्थितो नित्यः वृश्चिकः शुभ सूर्य नक्षत्राः उत्तरः। या पवित्र दिनी शिवगौरा पूजन प्रीत्यर्थ श्री महागणपती देवता पूजन करिष्ये। पायाजवळ ठेवायचं। ओम सर्वेभ्यो देवभ्यो नमो नमः, सर्वेभ्यो ब्राह्मणभ्यो नमो नमः। ओम श्री महागणपतिर्देवताभ्यो नमो नमः। ओम अपानाय स्वाहा व्यानाय स्वाहा उदनाय स्वाहा समानाय स्वाहा ब्रह्मणे स्वाहा। ओम ब्रह्मार्पणं ब्रह्माविर्ब्रह्मागणं ब्रह्मेण तेन गन्तव्यम्। ओंकार प्रथमतन्यासामि नागाद्वितीयतन्यासामि सोमं तृतीयतन्यासामि प्रजापति पंचतन्यासामि वायु सप्ततन्यासामि अष्टदेवान् सूर्य। खांद्याकडे इकडे बाहेर। ओम श्री महागणपति देवताभ्यो नमो नमः। उपनयनं समर्पयामि। सर्वेभ्य देवभ्यो नमो नमः। सर्वेभ्य ब्राह्मणभ्यो नमो नमः। ओम श्री महागणपति देवता।